शतनामस्तोत्रमहामन्त्रस्य ब्रह्मा ऋष्यनुष्टुप्छन्दवश्री अन्नपूर्णेश्वरी देवता स्वधा बीजं स्वाहा शक्तिः ॐ कीलकम् मम सर्वाभीष्ट प्रसाद सिद्ध्यर्थे जुपे विनियोगः। शिवा देवी भीमा पुष्टिः सरस्वती सर्वज्ञा पार्वती दुर्गा शर्वारी। वेदवेद्या महाविद्या विद्यादात्री विशारदा कुमारी त्रिपुरा बाला लक्ष्मी श्री जननी तथा गणेशजननी शक्तिः कुमारजननी शुभा। भोगप्रदा भगवती भक्ताभीष्टप्रदायिनी भवरोगहरा भव्याशुभ्रा शुभप्रदा शुभारनन्ता वृत्तपीनपयोधरा अम्बा संहारमधनी मृडानी सर्वमङ्गला विष्णुसंसेविता सिद्धा ब्रह्माणी सुरसेविता। परमानन्ददा शान्ति परमानन्दरूपिणी प्रदा
सर्वाङ्गी सच्चिदानन्दलक्षणा नाम्नामष्टोत्तरशतमम्बायाः पुण्यकारणं सर्वसौभाग्यसिद्ध्यर्थं जपनीयं प्रयत्नतः इदं जपाधिकारस्तु प्राणमेव ततस्तुत आवहन्तीति मन्त्रेण प्रत्येकं च यथाक्रमम् द्रव्यं तर्पणं नित्यं पीठमन्त्रेति मूलवत् तत्तन्मन्त्रेति होमेति कर्तव्यश्चेति मालवत् एतानि दिव्यनामानि श्रुत्वा ध्यात्वा निरन्तरं स्तुत्वा देवीं च सततं सर्वान् कामानवाप्नुहि इति शीघ्रं परखन्वेदागमत्तपुच्छोद्दिशिगरहस्री अन्नपूर्णाष्टोत्तरशतनामस्तोत्रम् థ్యాంక్స్ ఫర్ వాచింగ్. వీడియో నచ్చితే లైక్ చేసి షేర్ చేసి కామెంట్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని అప్డేట్స్ కోసం బెల్ ఐకాన్ ట్యాప్ చేయండి. ఛానల్ని సపోర్ట్ చేయండి. థ్యాంక్ యూ సో మచ్. బై బై. హ్యావ్ ఏ గుడ్ డే.